निष्कोदरर्दर्च शतग्रामीण भूपति शताश्वक्षत्रियो राजा श्लोकेन पंडिता शतम विहाय भोक्तव्यम् सहस्रं स्नानम् आचरेत् लक्ष्यं विहाय दातव्यम् कोटिं त्यक्त्वा हरिं भजे। अहं सर्वस्य प्रभो मत सर्वं प्रवर्तते इति मत्वा वचन्ते मां उद्भाव समन्विता दिवसेनैव तत्कुर्यात् येन राजसो सुखं वसेत् अष्टमसेन तत्कुर्यात् येन वैश्ये सुखं वसेत् पूर्वे वैश्ये तत्कुर्यात् येन वृद्ध सुखं वसेत् तव जीवं च तत्कुर्यात् येन वैद्य सुखं वसेत् विद्वं च न पत्वं च नैकतुल्यं कदाचन प्रदेशे पूज्यते राजा विद्वां सर्वत्र पूज्यते। श्लोकेन वा तदर्थेन पादेन एकाक्षरेण वा अवन्द्यं दिवसं कुर्यात् धनत्यायेन कर्मभिः मत्तः परतरं नान्यत् निश्चितस्ति धनञ्जय मयि सर्वमिदं क्रोधं श्रुते मुनिगणा इव। रक्षितो नापि दुर्मीक्षं जगतमासि बाधकम्
श्रेष्ठः तत्तदे वैचन जनः प्रमाणं कुरुते लोकस्तनु वर्तते काकचेष्टोपकूदानं श्यामलित्वा तथैव च अल्पहारी गृहत्यागि विद्यादीपश्च लक्षणम् तद्वित्तीप्रतिपातेन त्रिप्रश्नेन सेवेयः उपदेक्षन्ति ज्ञानम् ज्ञानिनस्तत्त्वदर्शिनः जन्म कर्म च मेधव्यम् कृष्णा।